నమస్తే. ఇన్నాళ్ళు నన్ను సపోర్ట్ చేస్తూ, ఎంకరేజ్ చేస్తూ మీ ప్రేమని నాకు అందిస్తున్న ప్రతి ఒక్కరికి కృతజ్ఞతలు. అలాగే ఈ వీడియో కూడా ఖచ్చితంగా మీకు ఉపయోగపడుతుంది. లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేసి మీ సపోర్ట్‌ని నాకు అందించండి. అలాగే ఈ వీడియో పట్ల మీకున్న అభిప్రాయాన్ని కామెంట్ సెక్షన్‌లో కామెంట్ చేసి తెలియజేయండి. ఇప్పుడు వీడియోని చూద్దాం. ఆచమ్య ओं केशवाय नमः स्वाहा नारायणाय स्वाहा ओं माधवाय स्वाहा ओं गोविंदाय नमः ओं केशवाय स्वाहा ओं नारायणाय स्वाहा ओं माधवाय स्वाहा ओं गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षजाय नमः नरसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः प्राणायामः प्रणवस्य परब्रह्मणे परमात्मा देवता देवी गायत्री छन्दः प्राणायामे नियोगः ओं भूः ओं भुवः ओं सुवः ओं महः ओं जनः ओं तपः ओं सत्यम् ओम आपो ज्योतिषमृतं ब्रह्मपूर्वस्वरों श्रीमन्महागणाधिपतये नमः अद्य पूर्वो चरित एवं एवं गणाविशेषविशिष्टायां शुभतिथौ यजमानेन यजमानस्य यजमानेन व्रतोऽहं यजमानानां श्रेयसम्पादनार्थं मनोकामना फलसिद्ध्यर्थं करिष्यमाणा सग्रामकपूर्वक दत्तयागाङ्गभूतम् आचार्यस्य अनुज्ञया आचार्यकर्म करिष्ये तत्रादो निरता सिद्ध्यर्थं महागणपते स्मरणं आसनोपवेशनं शरीर शुद्ध्यर्थं षडङ्गन्यासं मुख्य ब्रह्मादिदेवता स्थापनं मुख्यदेवता स्थापनम् आदित्यादि नवग्रहदेवता स्थापनं तत्पूजनं च करिष्ये ओम गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणान् ब्रह्मणस्पदान् शृण्वन्नोतमसीदसादनम् श्रीमन्महागणाधिपतये नमः नमस्कारं समर्पयामि प्रचिन्तिमन्त्रस्य वीरपृष्ठऋषे कुर्मो देवता सुतरं छन्दः आसने वियोगः प्रत्युत्तया तदालोका देवी त्वं विष्णुना धृता त्वं च धारय मां देवी पवित्रं कुर्चासनम् अपसर्पन्तु ते भूता दीक्षदौष्ट्र महाकाय कल्पान्तदवनोपमा वैरवाय नमस्तुभ्यं दातुमर्हसि समुद्रवसने देवी पर्वतस्तरमण्डले विष्णुपत्नी नमस्तुभ्यं पादस्पर्शं क्षमस्व मे ओम भूर्भुवस्वः अनुष्ठाभ्यां नमः हृदयाय नमः ओम भूर्भुवस्वः दधनीभ्यां नमः शिरसे स्वाहा ओम भूर्भुवस्वः मध्यमाभ्यां नमः शिखाय विचडो ओम भूर्भुवस्वः अनामिकाभ्यां नमः कवचाय ओम भूर्भुवस्वः कनिष्ठिकाभ्यां नमः नेत्रत्रयाय विचडो ओम भूर्भुवस्वः करतलकरपृष्ठाभ्यां नमः अस्त्राय पट इति दिग्बन्धः कलशाराधनम् कलशस्य मुखे अपसर्पन्त ते भूता ये भूता भूमिसंस्थिताः ये भूता विघ्नकर्तारस्ते गच्छन्तु शवाग्नया पक्रामन्त भूतानि विजाच सर्वतो दिशं सर्वेषापि विरोधेन यज्ञकाले सदा पठेत् यतत्र संस्थितं भूतं स्नानमाश्रित्य सर्वदा स्नानं त्यक्त्वा यत्रं यत्रस्तं तत्र गच्छतु भद्रङ्कर्णे विष्णुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्पष्टभागं स्वस्तनोभिः विषयमदेवहितङ्गिरायोः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु देवा यान्तु यान्तु धानापयान्तु विष्णोर्देवो प्रादेशमात्रं कुर्यात् मध्ये ब्रह्माणम् ओम ब्रह्मज्ञानं प्रथमं पुरस्तात् द्विषेमतः सुरुचो वेन आवः समुद्रयापमास्य विष्ठा सतश्च योनिमसतश्च विवः ओम भूर्भुवस्वः ब्रह्मणे नमः ब्रह्माणम् आवाहयामि ओम भूर्भुवस्वः सोमाय नमः ओम भूर्भुवस्वः ईशानाय नमः ओम भूर्भुवस्वः इन्द्राय नमः ओम भूर्भुवस्वः अग्नये नमः ओम भूर्भुवस्वः यमाय नमः ओम भूर्भुवस्वः निररतये नमः ओम भूर्भुवस्वः वरुणाय नमः ओम भूर्भुवस्वः वायवे नमः ओम भूर्भुवस्वः एकादश रुद्रेभ्यो नमः ओम भूर्भुवस्वः द्वादशादित्येभ्यो नमः ओम भूर्भुवस्वः अश्वेभ्यां नमः ओम भूर्भुवस्वः विश्वेभ्यो देवेभ्यो नमः ओम भूर्भुवस्वः सप्तयक्षेभ्यो नमः ओम भूर्भुवस्वः सर्पेभ्यो नमः ओम भूर्भुवस्वः गन्धर्वाप्सरोभ्यो नमः ओम भूर्भुवस्वः स्कन्दाय नमः ओम भूर्भुवस्वः नन्दीश्वराय नमः ओम भूर्भुवस्वः शूलाय नमः ओम भूर्भुवस्वः महाकालाय नमः ओम भूर्भुवस्वः दक्षाय नमः ओम भूर्भुवस्वः दुर्गायै नमः ओम भूर्भुवस्वः विष्णवे नमः ओम भूर्भुवस्वः स्वधायै नमः ओम भूर्भुवस्वः मृत्युरोगेभ्यो नमः ओम भूर्भुवस्वः गणपतये नमः ओम भूर्भुवस्वः अद्भ्यो नमः ओम भूर्भुवस्वः मरुद्भ्यो नमः ओम भूर्भुवस्वः पृथिव्यै नमः ओम भूर्भुवस्वः गङ्गाजनदीभ्यो नमः ओम भूर्भुवस्वः सप्तसागरेभ्यो नमः ओम भूर्भुवस्वः मेरवे नमः ओम भूर्भुवस्वः गदायै नमः ओम भूर्भुवस्वः त्रिशूलाय नमः
ఓం భూర్భువస్వ వజ్రాయ నమః ఓం భూర్భువస్వ శక్తయే నమః ఓం భూర్భువస్వ దండాయ నమః ఓం భూర్భువస్వ ఖడ్గాయ నమః ఓం భూర్భువస్వ పాశాయ నమః ఓం భూర్భువస్వ అంకుశాయ నమః ఓం భూర్భువస్వ గౌతమాయ నమః ఓం భూర్భువస్వ భరద్వాజాయ నమః ఓం భూర్భువస్వ విశ్వామిత్రాయ నమః ఓం భూర్భువస్వ కశ్యపాయ నమః ఓం భూర్భువస్వ జమదగ్నయే నమః ఓం భూర్భువస్వ వసిష్ఠాయ నమః ఓం భూర్భువస్వ అత్రయే నమః ఓం భూర్భువస్వ అరుంధత్యై నమః ఓం భూర్భువస్వ ఐంద్రియై నమః ఓం భూర్భువస్వ కౌమార్యై నమః ఓం భూర్భువస్వ బ్రాహ్మ్యై నమః ఓం భూర్భువస్వ వారాహ్యై నమః ఓం భూర్భువస్వ చాముండాయై నమః ఓం భూర్భువస్వ వైష్ణవ్యై నమః ఓం భూర్భువస్వ మహేశ్వర్యై నమః ఓం భూర్భువస్వ వైనాయక్యై నమః ఓం భూర్భువస్వ బ్రహ్మాండ మండల దేవతాభ్యో నమః సకలోపచారార్థే मुख्य देवतान् आवाह्य ओम ब्रह्मज्ञानं प्रथमं पुरस्ताद्विसेमतः सुरुचो वेन आवह समुद्रजापमास्य विष्ठाः सतश्च योनिमसतः ओम महेद्योः पृथिवी च न इमं यज्ञं विमिक्षतां विवृता ओम ओषधयः संवदन्ते सोमेन सह राज्ञा यस्मै करोति ब्राह्मणस्तं राजन् वारयावसे ओम आकलशेषु धावते पवित्रे परिषिच्यते उभे यज्ञेषु वर्धते ओम इमं मे गंगे यमुने सरस्वती शुद्धदृष्टोमं सदा परुष्ण्या असक्रिया वर्तते वितस्तजार्जिकेय षड्खासु शोभया गन्धद्वारान्दुरादर्शानि नित्यपुष्टाङ्गरीषणीं ईश्वरीं सर्वभूतानां तामिहो भक्वजय श्रियं काण्डात् प्ररोहन्ते परुषः परुषः परे देवानो दूर्वे प्रतनु सहस्रेण शतेन चामश्वत्थेवो निषदानं पर्णेवो वसतिष्कृता गोभाजित किलासरयत्सनवथ पूरुषं फलिनीर्या फला पुष्पायाश्च पुष्पिणी बृहस्पति प्रसूतास्तानो मुञ्चन्त्वगं हसः कैरत्नानि दाशुते स्वाति सविता भग तं भागं चित्रमे एमहे हिरण्यरूपस्य हिरण्यचन्द्रपानपात्स्य हिरण्यवर्णः हिरण्यजात्पर्योने निषद्या हिरण्यदातु दत्यन्दामस्मे सुवासा प्रीतागा शौचया भवति जायमानः तन्धैरा आसकवयो नयन्ति स्वाध्यो मनसा देवजन्ताः पूर्णादर विप्रापत सुपूर्णा पुनरापत वस्नेव विक्रीणावहै समूर्जगं शतक्रतो तत्त्वायामि शुनस्य पूर्णस्तिष्ठपा येषु कलशेषु वरुणावाहने विनियोगः ॐ तत्त्वायामि ब्रह्मणा वन्दमानस्तदाजा आस्ते यजमानो हविर्भिः अहेळमानो वर्णे अबोद्धरशुङ्गमानाय प्रमोषे येषु कलशेषु वर्णं साङ्गं सपरिवारं साधुतं सुजतिकम् ॐ अग्निन्दूतं वृणीमहे होतारं विश्ववेदसम् ॐ येषामीशे पशुपतिः पशूनां चतुष्पदा मधुदद्यपदा ओम भूर्भुवस्वादि प्रत्यदेवता सहित आदित्याय नमः आदित्यं आवाहयामि स्थापयामि पूजयामि ओम आप्यायस्व समेत ते विश्वतः सोम वृष्णीयम् भवावाचस्य संगते ओम अप्सुमे सोमो अब्रवीदन्तर्विश्वानि भेषजा अग्नि च विश्वशम्भवमापश्च विश्वभेषजी ओम गौरीमिमाय सलिलानि तक्षति एकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषि सहस्राक्षरा परमेभ्यो मन्द ओम भूर्भुवस्वः आदिदेवता प्रत्यदेवता सहित सोमाय नमः सोमम् आवाहयामि स्थापयामि पूजयामि मे स्थापयामि पूजयामि ओम केतं कण्वन्न केतवे पेशो मर्या अपेशसे समशद्भरजा यथाः ओम ब्रह्मा देवानां पदवीः कवीनां ऋषिर्विप्राणां महिषो मृगाणां श्येनो गृध्राणागस्वदधर्वणानागं सोम पवित्रमत्ते तिरेवन्ना ओम सचित्रचित्रं चितयन्तमस्मे चित्रक्षत्रतमं वयोधा चन्द्रगं रयिं पुरवीरं बृहन्तं चन्द्रचन्द्राभिर्गृणते जवस्व ओम भूर्भुवस्वादि प्रत्यदेवता सहित केतवे नमः ओम प्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहगुं शूरमिन्द्रम् भुवेन शक्रं पुरोहोतमिन्द्रज्ञ स्वस्ति नो मघवाधात्विन्द्रः ओम भूर्भुवस्वः इंद्राय नमः इन्द्रम् आवाहयामि ओम अग्निन्दु अग्निर्दाद्यवनं वीरपेशा अग्निर्षय्य सहस्रा सनोति अग्निर्दहब्बमातदानाग्निर्धावानि वृथा पुरुत्रा ओम भूर्भुवस्वः अग्नये नमः अग्निम् आवाहयामि ओम यमोदाधार पृथिवीं यमो विश्वमिदं जगत् यमाय सर्वमित्रस्थे यत्प्राणद्वाजरक्षतम् ओम भूर्भुवस्वः यमाय नमः यमम् आवाहयामि ओम असम्मन्तमिदमानमिच्छस्तेन सेत्यान्तस्करस्यान्वेषे यामि मुखे आचमनीयं समर्पयामि स्नानम् ओम आपोहिष्ठामयो भवस्तान ऊर्जे दधातना महेरणाय चक्षसे यो वश्यवतमोरसस्तस्य भार्यते हनः उषतीरिव मातरः तस्मा अरङ्गमामभो यस्य क्षयाय जिन्वथा आपो जनयथा चनः ओम भूर्भुवस्वः అక్కడ బయట ఉన్నారు
ज्योतानरात्रि सप्तविधप्रकाश सप्ते करते पूर्णानन्दे जालो भोनो मीति उदरोहि शिवराम विद्यानवदीप्ति जय देव जय देव जय देव जय देव जय नीलांजना नीलांजनमोहा सूर्यात्मकर्णा जय देव स्वामी नरसिंहावरत्वती के मंगल कामी सकाम फल तृप्ति के मंगल योगामंगली नामाया के मंगल देवान रत्य पिलाया के मंगल भक्तजन भक्ता के मंगल भक्तिंदु भजतु में भोक्ता के मंगल भीमानंदपुरा गाथा के मंगल भीमानंदर गुरु वेशा के मंगल स्वामी नरसिंहावरत्वती के गुरु मोती के यति मंगल मंगल गामी कामल तृप्ति के मंगल स्तुति स्तुति मंगलानि भवन्तु ओम यज्ञेन यज्ञमेन देवाः आत्मानि सर्वाण्या सत्य देहनाकं महिमानस्य सत्ये यत्र पूर्वे साध्यासन्ति देवाः राजाधिराजाय प्रसन्न सागिने नमो वयं वै श्रवणाय कुर्महे कामाय मह्यम् महाराजमाधिपत्यमयं परत परिवेष्टारो अविष्टस्य कामप्रेर्विश्वे देवा सभासदैते प्रमुक्तिदायकं प्रभौ प्रभुप्रवर्धकं पुनातो भक्तिकारकं रघोत्तमाख्यवान् అన్నయ్యకి ఇచ్చా అన్నయ్య అన్నయ్య गंगाभावं शरीराभं दैन्यं कल्परस्ततः रामं कामं च दैन्यं च ब्रह्मानन्दं परमसुखदं केवलं ध्यानमूर्तिं अद्वादीतं गगनसदृशं अत्मस्यामीमस्यम् एकं विश्वं विदुरमण्डलं सर्वदि साक्षिभूतम् आदितं त्रिगुणरहितं सद्गुरुं ब्रह्ममाक्षि अनन्तकोटि ब्रह्माण्डनायक राजाधिराजदेवदेवोन्नतकामणि कपलराजक सूत्राधार तत्रो श्रीपादश्रीवल्लभदेवं नरसिंहदत्तात्रेय महाराज की जय भगवंतन की जय बालगोपाल की जय गोमाता की जय सर्वे जनाः सुखिनो भवन्तु तथास्तु ओम सदाजुभाय समवीर्याय सतोमजे विमानिशारे सतयो शरदो अदितारिन्द्रो ने शतलितारुष्वा ये चत्वारः पतयो देवयाना अन्तराज्या वा पृथिवीयन्ते ఏమండి ప్రసాదం ओम शतमा सर्वाभ्यो वा देवताभ्यो नमोते यो होति यथा खलु वैधेनं तीर्थे तर्पयते एवमग्निहोत्री यजमानं तर्पयते प्रप्यते प्रजया पशुभिः प्रसुवर्गल्लोकं जानाति पश्यति पुत्रं पश्यति पौत्रं प्रजया पशुभिर्मिथुनैर्जायते यस्यैवं विदुषो अग्निहोत्रं जुह्वति
योचैन देवं वेद शतमानं भवति शतायुः पुरुषस्करेन्द्रियायुष्केलेन्द्रिये प्रतिष्ठते आयुष्यमारोग्यमाविधाक्षोभमानं महीयते ఎవరండి మీరు పెట్టండి आप रिजर्व है तो उधर రండి మీరు हाँ, वो తెచ్చారు మీరు जो लाया పెట్టండి. वही दीजिए आपको ఆ. ఒక రెండు పళ్ళు ఇవ్వండి. బాబాయ్ గారు మీరు అన్ని ఆరెంజే కడుతున్నారు ఈసారి పింక్ కట్టుకోండి. ఆ.